सवर्णदीर्घसन्धिः। अ अधिकम् अ आ, इ अधिकम् इ ई, उ अधिकम् उ ऊ, ऋ अधिकम् ऋ ऋ, न अधिकम् अस्ति नास्ति। हरि अधिकम् इन्द्रः हरीन्द्रः, उमा अधिकम् अपि उमापि, गिरि अधिकम् ईशः गिरीशः, भानु अधिकम् उदयः भानोदयः, विद्या अधिकम् आलयः विद्यालयः, पार्वती अधिकम् ईशः पार्वतीशः, पितृ अधिकं ऋणं पितॄणाम्। एवं पूर्वपदस्य अन्तिमाक्षरम् उत्तरपदस्य आद्याक्षरमपि योजयित्वा सन्धिः भवति।